श्रीम् ईश्वरजय नमः श्रीं शिवाय नमः श्रीं वाङ्मात्रायै नमः श्रीं महारात्र्यै नमः श्रीं कालदात्र्यै नमः श्रीं त्रिलोचनायै नमः श्रीं महाकाल्यै नमः श्रीं कपाल्यै नमः श्रीं तस्यै नमः श्री महागौर नम श्री तिरोतमा जय नम श्रींका जय नम श्री जय नम श्री विक्रांता नम श्री का नम श्री कामला जय नम श्री शुभा नम श्री चंडिका जय नम श्रीञ्चडरूपायै नमः श्रीं चामुण्डायै नमः श्रील्लिङ्गधारिण्यै नमः श्रीं त्रैलोक्यविजयादेव्यै नमः श्रीं त्रैलोक्यविजयायै नमः श्री उत्तमायै नमः श्रींसिद्धलक्ष्म्यै नमः श्रीं, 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 श्रीं महालक्ष्म्यै नमः श्रीं मोक्षमार्गप्रदायिन्यै नमः श्रीं उमायै नमः श्रीं भगवत्यै नमः श्रीं दुर्गायै नमः श्रीं चण्ड्यै नमः श्रीं दाक्षायण्यै नमः श्रीं परायै नमः श्रीं प्रत्यङ्गिरायै नमः श्रीं धरायै नमः श्रीं वेलायै नमः श्रीं लोकमात्रे नमः श्रीं हरिप्रियायै नमः श्रीं पार्गवत्यै नमः श्रीं रमादेव्यै नमः श्रीं ब्रह्मणे नमः श्रीं विद्याप्रदायिन्यै नमः अरूपायै नमः श्रीं बहुरूपायै नमः श्री नमः नम श्रीमतण्य नम श्री पंचभूतात्काय नम श्री वाण्य नम श्री पंचईका नम श्री पंच नम श्री शक्ति नम श्री श्री पंक्य नम श्री भक्ति भक्त प्रदायै नमः श्री अंबिकाये नमः श्री गागये नमः श्री शांत रूपकारये